या कुंदेन्दु तुषारे हारे धवला या शुभ्रवस्त्रावृता या वीणा वरदंड मंडित करा या श्वेत पद्मासना या ब्रह्माच्युत शंकर प्रभृतिर्भिर् देवै सदा वंदिता सा मां पातु सरस्वती भगवती निशेष जाड्यापहा शुक्लां ब्रह्म विचार सार परमा आद्यां जगद्वापिनी वीणा पुस्तक धारिणी अभयदां जाड्यांधकारापहां हस्ते स्फाटिक मालिकां विदधतीं पद्मासने संस्थितां वंदितां परमेश्वरीं भगवतीं बुद्धि प्रदां शारदां। हरि ओम छात्राः, कथं सन्ति भवन्तः? अस्तु, तर्हि ह्यः अस्माकं कक्षायां किं किं जातं, वयं किं किं पठितवन्तः, किमपि स्मरणम् अस्ति वा? हरि ओम्, भवतः ध्वनि न आयाति तरुण। ह्यस्तन कक्षायां वयं किं किं पठितवन्तः? अस्माकं पञ्चाङ्गस्य विषयः पूर्णः जातः ह्यस्तन कक्षायां, भवन्तः तु विस्मितः खलु? अस्तु, तर्हि अद्य वयं किम्? अस्तु, तर्हि अद्य वयं नूतनविषये प्रविशामः। भवन्तः स्वकीय स्क्रीन् उपरि पश्यन्तु। स्क्रीन् शेर् भवति वा? दृश्यते खलु? न दृश्यते महोदय। अस्तु, एवं वा, एकनिमेष तिष्ठन्तु। इदानीं दृश्यते वा? अस्तु, तर्हि अथ किम्? आम्, इति कुण्डलीचित्रं, जन्माङ्गस्य चित्रं। यदि भवन्तः जानन्ति एव इति कुण्डलीचित्रं, तर्हि वदन्तु एकस्मिन् जन्माङ्गे कति भावाः भवन्ति? आं, सम्यक्। भवन्तः इत्यस्य स्क्रीन्शाट् स्वीकुर्वन्तु। अस्तु, तर्हि एकस्मिन् जन्माङ्गे द्वादश भावाः भवन्ति, तेषां नाम जानन्ति वा भवन्तः? हरि ओम्, द्वादशभावानां नामानि जानन्ति वा? वदतु तर्हि। देहद्रव्यप्राक्रमो सुक्षुतो शत्रु कलत्रमिति भाग्यं राज्यपदं क्रमेण गदिता लापव्ययो लग्नतः। अस्तु, उत्तमः प्रयासः। इदानीम् अहं भवतान् सर्वान् केषुचित् चतुर्षु समूहेषु विभज्य विभिन्नानि क्रियाकलापानि प्रदास्यामि। पश्यन्तु, प्रथमे समूहे सन्ति तरुणः, योगेशः, हितेशश्च।
तेषां कार्यम् अस्ति प्रथमे द्वितीये तृतीये च भावे का विशेषता भवति अपि च तेषां संज्ञा का अस्ति एतेषां त्रयाणां भावस्य विषये भवन्तः किं किं जानन्ति इति अन्वेषणं कुर्वन्तु। द्वितीये समूहे सन्ति प्रियंका संकर्षणः नरेन्द्रश्च भवन्तः चतुर्थं पञ्चम षष्ठं भावस्य विषये अन्वेषणं कुर्वन्तु। तृतीये भावे ये सन्ति तेषां नाम अस्ति अखिलेशः शुभ्रांशु रवि भवद्भिः सप्तमे अष्टमे नवमे च भावे अन्वेषणं करणीयम् अस्ति। इदानीम् अन्तिमे समूहे ये सन्ति तेषां नाम अस्ति ममता पूरण तरुणश्च भवद्भिः दशम एकादश द्वादश च भावे वक्तव्यम् अस्ति। इदानीं तरुणः प्रप्रथमं प्रथम समूहतः तरुणः भवान् वदतु प्रथम भावस्य विषये। भवतः ध्वनि बहु न्यूना आगच्छति। सम्यक् आगच्छति महोदय ध्वनि? आम् इदानीं सम्यक्। प्रथम भावस्य सन्दर्भे अहं यद् वदिष्यामि लग्न इति लग्न अपि इति कथ्यते शक्नुमः। अस्तु इदानीमे प्रथम समूहता एव योगेशः भवान् द्वितीय भावस्य विषये वदतु। आम् द्वितीय भावस्य उपनाम धनम् अस्ति तृतीय भावस्य संज्ञानाम धनम् अस्ति तृतीय भावस्य विभिन्न क्षेत्रस्य विचारं क्रियते यथा संपत्ति कुटुम्ब इत्यादि। अस्तु सुन्दरम्। इदानीं प्रथम समूहतः एव हितेशः भवान् तृतीय भावस्य विषये वदतु। तृतीय भावस्य संज्ञा सहज अस्ति अस्मिन् भावेन भ्राता भगिनी यश पराक्रम इत्यादि विचारः क्रियते। अस्तु इदानीं द्वितीय समूहतः प्रियंका भवती चतुर्थ भावस्य विषये वदतु। अस्तु पर्याप्तं पर्याप्तं बहु सुन्दरम्। इदानीं संकर्षणः भवान् पञ्चम भावस्य विषये वदतु। महोदय पञ्चम भावस्य संज्ञा इति संतान सुख इति अहं जानामि। अस्तु चिन्ता नास्ति। नरेन्द्रः भवान् षष्ठम भावस्य विषये वदतु। षष्ठम भावस्य रिपु रोग शत्रु व्यसन चोट घाव मापः पक्षः स्वजनः विरोधः धोका मनः संतापः विवादः अनेकानि विषयानि सन्ति। सम्यक्। इदानीं तृतीयसमूहतः शुभ्रांशु क्षम्यताम् अखिलेशः भवान् सप्तम भावस्य विषये वदतु। सप्तम भावस्य विषयः स्त्रीलाभः व्यापारः स्त्रीविवादः कामकलायाः च। सम्यक्। शुभ्रांशु भवान् अष्टम भावस्य विषये वदतु। आयु मृत्युस्थान पूर्व जन्म आदि वृत्तांत अष्टम भाव विचार्यते। सम्यक्। रवि भवान नवम भावस्य विषये वदतु। रवि ध्वनि आयाति वा? रवि है नहीं साक्षी। अस्तु चिंता नास्ति। शुभ्रांशु भवान एव वदतु नवम भावस्य विषये। नवम भावस्य विषये नवम भाग धर्म भातृपत्नी तीर्थयात्रा धर्मस्थान इत्येषां विषये नवम भावात् विचर्यते। अस्तु ममता अंतिम समूहता ममता भवती दशम भावस्य विषये वदतु। दशम भावः पिता पिता राज्य कर्म प्रभुता अधिकार प्रतिष्ठा राजयोग कारोबार आदि। सम्यक्। दशम भावस्थानमे पूरण
भवान एकादश क्षम्यताम् एकादश भावस्य विषये वदतु। लाभ ग्रहयाम अस्ति। इस एकादश भाव में लाभ वगैरह देखा जाता है। अस्तु सम्यक। तरुणः अंतिम भावस्य विषये अर्थात द्वादश भावस्य का विशेषता किं जानाति भवान् इति वदतु। महोदय द्वादश भावस्य विशेषता इति इति अस्ति द्वादश भावः वय अपि कथ्यते मोक्षः अपि। अस्तु सम्यक्। भवन्तः सर्वे एव छात्राः उत्कृष्टाः प्रतीयन्ते, जिज्ञासवः अपि सन्ति, तथापि किञ्चित् संशोध्य किञ्चित् विस्तारेण अहं विषयं प्रबोधयामि। जातकलङ्कार जातकलङ्कार ग्रन्थे संज्ञानाम् अध्याये इदं श्लोकं वर्तते तन्वादी द्वादश भावनाम विषये। देहं द्रव्यपराक्रमौ सुखसुतौ सुखं शत्रुकलत्रमिति भाग्यं राज्यपदं क्रमेण गदिता लाभव्ययो लग्नतः। भावा द्वादश तत्र सौख्य सौख्यशरणं देहे मतं देहिनां तस्मादेवं शुभाशुभाख्यं फलजः कार्यो बुधैर्निर्णयः इति। लग्नतः व्ययपर्यन्तं द्वादश भावानां नामानि क्रमशः ये सन्ति अहं वदामि, इदानीं भवन्तः ध्यानेन शृण्वन्तु। तनुः धनं सहजः सुखं सुतं रिपुः भार्या आयुः धर्मः कर्मः आयः व्ययश्चेति इति द्वादश भावाः। अत्र देहभावः एव प्राणिनां सुखस्य स्थानं मन्यन्ते, अतः विद्वद्भिः देहभावेनैव प्राणिनां शुभाशुभफलं विचारणीयम्। भवन्तः अवगतवन्तः खलु? अस्तु तर्हि किञ्चित् अभ्यासं कुर्मः। प्रियङ्का कति भावाः भवन्ति? द्वादश भावाः। सम्यक्। पूर्ण प्रथम पञ्चभावानां नामानि वदतु। नास्ति वा कक्षायां? अस्तु ममता भवती वदतु प्रथम पञ्चभावानां नामानि। अखिलेशः प्रथम पञ्चभावानां नामानि वदतु, इदानीमेव प्रोक्तं मया। तनुः धनः सहजः अम्बा पुत्र। अस्तु पर्याप्तं। तरुणः द्वादश भावानां विचारणीयाः विषयाः के? महोदय प्रथम भावतः लग्न होरा तनु इति देहस्य विचारः वयं प्रथम भावतः कर्तुं शक्यते। द्वितीय भावात् वाणी धनम् इति, तृतीय भावात् सहज भ्राता आदिषु, चतुर्थ भावात् मातृः, पंचम विद्या बुद्धि च, षष्ठम रिपुः च रोगं संदर्भे वयं विचारं कर्तुं शक्नुमः। सप्तम भावात् भार्या कलत्र व्यापार वाणिज्य इत्यादि विषये, अष्टम भावात् मृत्यु रन्ध्रश्छिद्र इति किञ्चित् किञ्चित् दुर्घटनानां विवरणं वयं प्राप्तुं कर्तुं शक्नुमहे। नवम भावात् धर्म राज्य, दशम भावात् पितु, एतस्य विचारः करणीयः। एकादश भावात् लाभः ज्येष्ठ सहोदरः इत्यस्य विचारः। द्वादश भावात् प्रवास इत्यस्य विचारः कर्तुं शक्नुमः। अस्तु बहु सुन्दरं बहु सुन्दरम्। इदानीं शुभ्रांशु अन्तिम पञ्चभावानां नामानि भवान् वदतु। शुभ्रांशु धर्म कर्म आय व्यय अन्तिम पञ्चभावानां नामानि। सुन्दरं। शंकरषण कंटक भावाः के सन्ति? कंटक भावाः प्रथमः चतुर्थः सप्तमः दशमश्च भावाः कंटक भावाः सन्ति। योगेशः द्वितीय भावस्य का संज्ञा? धन संज्ञा। सुन्दरम्। नरेन्द्रः अम्बरः इति कस्य भावस्य परिभाषा अस्ति? सम्भवतः दशम। अस्तु अखिलेशः रिपुः इति नाम्ना को भावः ज्ञायते? षष्ठभावः। सुन्दरम्। बहु सुन्दरं सर्वेषाम् उत्तरम्। इदानीं भवद्भ्यः एकं गृहकार्यं वर्तते, यत् श्लोकं प्रोक्तं मया इदानीं तन्वादि द्वादश भावानां विषये
तद् भवद्भिः स्मरणं कृत्वा श्वः आगन्तव्यमस्ति। इदानीम् अद्यतनकक्षात्रयः समाप्यते। धन्यवादः।